अष्टमस्कन्धः अथ चतुर्थोऽध्यायः फोर्थ चैप्टर। श्रीशुक उवाच तदा देवर्षिगन्धर्वा ब्रह्मेशान पुरोगमाः मुमुचुः कुसुमासारं शंसन्तः कर्म तद्धरेः नेदुर्दुन्दुभयो दिव्या गन्धर्वा नर्तुर्जगुः ऋषयः चारणासिद्धाः तुष्टुवुः पुरुषोत्तमम् योऽसौ ग्राहः स वै सद्यः परमाश्चर्यरूपधृक् मुक्तः देवलशापेन ऊहुर्गन्धर्वसत्तमः प्रणम्य शिरसाधीशम् उत्तमश्लोकमव्ययम् अगायत यशोधाम कीर्तन्यगुणसत्कथं सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्यतं लोकस्य पश्यतो लोकं स्वं मगात् मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शात् विमुक्तः अज्ञानबन्धनात् प्राप्तः भगवतो रूपं पीतवासाः चतुर्भुजः स वै पूर्वमभूत् राजा पाण्ड्यो द्रविडसत्तमः इन्द्रद्युम्न इति ख्यातः विष्णुव्रतपरायणः स एकदाराधनकाल आत्मवान् गृहीतमौनव्रत ईश्वरं हरिं जटाधरस्तापस आप्लुतोच्युतं समर्चयामास कुलाचलाश्रमः यदृच्छया तत्र महायशा मुनिः समागमच्छिष्यगणैः परिश्रितः तं वीक्ष्य तूष्णीम् अकृतार्हणादिकं रहस्युपासीनं ऋषिश्चुकोपः तस्मा इमं शापमदाद् असाधुः अयं दुरात्मा कृतबुद्धिरद्य विप्रावमन्ता विशतां तमुन्धं यथा गजस्तब्धमतिः स एव। श्रीशुक उवाच एवं क्षप्त्वा गतो गस्त्यः भगवान् नृपसानुगः इन्द्रद्युम्नोऽपि राजर्षिः दिष्टं तदुपधारयन् आपन्नक्रौञ्जरीं योनिम् आत्मस्मृतिविनाशिनीं हरियर्चनानुभावेन यद्गजत्वेऽपि अनुस्मृतिः एवं विमोक्ष्य गजयूतपम् अब्जनाभः तेनापि पार्षदगतिं गमितेन युक्तः गन्धर्वसिद्धविबुधैरुपगीयमानकर्माद्भुतं स्वभवनं गरुडासनोगात् एतन्महाराज तवेरितो मया कृष्णानुभावो गजराजमोक्षणं स्वर्ग्यं यशस्यं कलिकल्मषापहं दुःस्वप्ननाशं कुरु वर्य शृण्वताम् यथानुकीर्तयन्त्येतत् श्रेयस्कामाद्विजातयः शुचयः प्रातरुत्थाय दुःस्वप्नाद्युपशान्तये इदमाह हरिप्रीतः गजेन्द्रं कुरु सत्तम शृण्वतां सर्वभूतानां सर्वभूतमयो विभुः। श्रीभगवानुवाच एमां त्वां च सरश्चेदं गिरिकन्दरकाननं वेत्रकीचकवेणूनां गुल्मानि सुरपादपान् शृङ्गाणीमानि दिष्ट्यानि ब्रह्मणो मे शिवस्य च क्षीरोदं मे प्रियं धाम श्वेतद्वीपं च भास्वरं श्रीवत्सं कौस्तुभं मालां गदां कौमोदकी मम सुदर्शनं पाञ्चजन्यं सुपर्णं पतगेश्वरं शेषं च मत्कलां सूक्ष्मां श्रियं देवीं मदाश्रयां ब्रह्माणं नारदं ऋषिं भवं प्रह्लादमेव च मत्स्यकूर्मवराहाद्यैः अवतारैः कृतानि मे कर्माणि अनन्तपुण्यानि सूर्यं सोमं हुताशनं
प्रणवं सत्यमव्यक्तं गोविप्रान् धर्ममव्ययं दाक्षायणीर्धर्मपत्नीः सोमकश्यपयोरपि गङ्गां सरस्वतीं नन्दां कालिन्दीं सितवारणं ध्रुवं ब्रह्मऋषीन् सप्त पुण्यश्लोकांश्च मानवान् उत्थाय पररात्रान्ते प्रयताः सुसमाहिताः स्मरन्ति मम रूपाणि मुच्यन्ते ह्येन सोऽखिलात् एमां स्तुवन्त्यनेनाङ्ग प्रतिबुद्ध्यनिशात्यये तेषां प्राणात्यये चाहं ददामि विमलां मतिं श्रीशुक उवाच इत्यादिश्य हृषीकेशः प्रद्माय जलजोत्तमं हर्षयन् विबुधानीकम् आरुरोगखकाधिपम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे गजेन्द्रमोक्षणं नाम चतुर्थोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।